हरि ओम् श्रीमान् विष्णुप्रजातो दशरथनृपते रामनाथोतनीतो विश्वामित्रेण मन्त्रा रुदनुजसहितास्ताटकाघातुकोऽस्त्रं ब्राह्माद्यं प्राप्य हत्वा निशिशरनिकरं यज्ञपालो विमोच्या हल्यां शापाच्च भङ्क्त्वा शिवधनुरुपयं जानकीं न प्रसीदेत् आयन् रामः भार्यो ध्वनिजसहजैर्भार्गवेश्वासरोषा दत्त्वा सुरारीं पुरगौतनुतास्तापसैर्भूपुष्क्यैः कल्याणानन्तधर्मो गुणलवरहितप्राणिनामन्तरात्मे त्याद्युक्ताश्चाभिषेके पुरजनमहितो मह्यतां मे वचोभिः कैकेयी प्रीतिहेतो गङ्गातारीगुहाट्यकृतरुचिरजटो ग्रीष्मते पुत्रमान्यः तीर्त्वा कृष्णां प्रयातो वतु निजममलं चित्रकूटं प्रपन्नं स्वाम्बाभिर्भ्रातरं तं श्रुतिजनकगतिः सान्त्वन्युप्ततीर्थः दत्त्वास्मै पादुके स्वे क्षितिभरणकृतौ शितं काकनेत्रं यस्या राज्योतृनाम्नो वनमतसुमितो दण्डकं तापसेष्टम् कुर्वन्हत्वा विराधं कलुकुलदमनं याचितस्तापसाग्र्यै स्तेशा दत्वाभयं स्वानसि धनुरिषुदी न पायात् आसीनपञ्चवट्यां मकुरुतविकृतां राक्षसीं योद्विसप्ता क्रव्यादानप्यनेका नतकरमवधि च त्रिशीर्षं मारीचं मार्गरूपं दशवदनहृतामाकृतिं भूमिजाम्याम् अन्विष्यन्नाथगृध्रं स्वगतिमतनयन् मामविघ्नन् कबन्धन् पम्पातीरं स गच्छन्निहकृतवसतिर्भक्तिष्ठश्शबर्यै दत्त्वा मुक्तिं प्रकुर्वन् हनुमतौदितं प्राप्तसुग्रीवसख्यः सप्तच्छित्त्वासालान्विधिवरवलिनो वालिभित्सूर्यसूनुं कुर्वाणो राज्यपालं समवतु निवसन् माल्यवत्कन्दरेऽसौ नीत्वा मासान् कपीशान्निहदशहरितप्रेषसीतां विचित्या यातश्रीमद्दनुमाद्गिरमतसमनुश्रुत्य गच्छन् कपीन्द्रियैः सुग्रीवाद्यैरसङ्ख्यैर्दशमुखसहजं मानयान्नाब्दिवाच दैत्यघ्नस्येतुकारे रिपुपुररुदवेद्वानवैरृगाति भग्नं कृत्वा दशास्यं गुरुतरवपुषं कुम्भकर्णं निहत्य प्रध्वस्ताशेषनागं पदकमलनतं रामः सर्वानुज्जीवयन्तं गिरिधरमनगाश्चाञ्जनीयं कपींस्वान् विज्ञानास्त्रेण रक्षन् समवतुदमयं लक्ष्मणाच्छक्रशत्रुं क्रव्यादानन्नसंख्यान् अपि दशवदनं ब्रह्मपूर्वै सुरेशैः पुष्पैराकीर्यमाणो हुतवहविमलम् आप्यसीतां विधाय रक्षोनाथं स्वभक्तं स्वपुरमतगतः पुष्पकस्तः समस्त्यै साम्राज्ये चाभिषिक्तो निजजनमखिलं मानयन्मे गतिः स्यात् रक्षं शूनीं समृद्धां नुत उतमुनिभिर्मानयन्वायुसूनुं प्रेष्यादित्यात्मजादीन्व्यतनुतभरतं यौवराज्येऽनुमान्या कार्येऽसौ मित्रमार्तष्वगदितकृतरिघ्नोतशत्रुघ्नो यो कत्वासौ दुष्टशूदृं द्विजसुतगुभवेत्कुम्भजान्मालबारी यज्ञं तन्मन्त्रिकोटिर्व्यतदुतभरताद्यैसुरानीशवाक्या द्यास्यन्धामात्रिपुरं भुजिमतसनयन्नात्मसून् स्वराज्ये कृत्वा श्रीरीहनूमादृतविमलचलाच्चामरच्छत्रशोभी ब्रह्माद्यै स्तूयमानो निजपुरविलसत्पादपद्मोऽवतान् श्री, इतिना श्री, श्री इति श्रीरामचरित्रमञ्जरीलेशतः कृता राघवेन्द्रेण इति न भूयाद् रामप्रसाददा इति श्रीमत्सुधीन्द्रकरकमलसञ्जाता श्रीराघवेन्द्र इति कृता श्रीरामचरिमञ्जरी सम्पूर्णा कृष्णार्पणमस्तु